वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वाग्देव्याः चरणारविन्दे नमस्कारान् समर्प्य अद्यतन वर्गस्य प्रारम्भं कुर्मः। गतवर्गे एकं श्लोकं दृष्टवन्तः, तस्य विवरणम् अग्रे पश्यामः इति उक्तवन्तः। अद्य तं श्लोकं दृष्ट्वा तस्य विवरणं पश्यामः। पञ्चानामपि भूतानाम् उत्कर्षं पुपुषुर्गुणाः न वेतस्मिन् महीपाले सर्वं नवमिवाभवत्। प्रथमं पदच्छेदः करणीयः। पदच्छेदं कुर्मः। पञ्चानाम् अपि भूतानाम् उत्कर्षं पुपुषुः गुणाः न वे तस्मिन् महीपाले सर्वं नवम् इव अभवत्। इदानीं श्लोकं पुनः पश्यामः, अनन्तरम् अन्वयं पश्यामः। पदच्छेदं कृतवन्तः। अन्वयः करणीयः चेत् प्रथमं किं करणीयं? श्लोके क्रियापदं किम् इति ज्ञातव्यम्। अतः प्रथमम् अस्मिन् श्लोके क्रियापदं किम् इति पश्यामः। पुपुषुः इति क्रियापदम् अस्ति। पुपुषुः इति क्रियापदम् अस्ति। बहुवचने अस्ति, अतः के पुपुषुः इति प्रश्नः भवति। कारणं क्रियापदं जानीमः, अनन्तरं कर्ता कः इति ज्ञातव्यम्। अतः कर्तृपदं किं? गुणाः पुपुषुः। कथं पुपुषुः? उत्कर्षं पुपुषुः। गुणाः उत्कर्षं पुपुषुः। केषां गुणाः? भूतानां गुणाः। कति भूतानि सन्ति? पञ्चभूतानि किल। अतः पञ्चानां भूतानां गुणाः उत्कर्षं पुपुषुः। गुणाः पञ्चभूतानाम् अपि गुणाः उत्कर्षं पुपुषुः इति भवति। श्लोकस्य अर्थविवरणं पश्यामः। प्रथमं क्रमेण पदस्थापनं कुर्मः, अनन्तरम् अर्थं पश्यामः। पूर्वार्धं दृष्टवन्तः, उत्तरार्धं पश्यामः। नवे तस्मिन् महीपाले सर्वं नवम् इव अभवत्। इदानीम् उत्तरपादे उत्तरार्धे अभवत् इति क्रियापदम् अस्ति। यदि क्रियापदद्वयम् अस्ति तर्हि वाक्यद्वयं भवति। अतः पूर्वम् एकं वाक्यं दृष्टवन्तः, पुपुषुः इति क्रियापदम् आश्रित्य। इदानीम् अभवत् इति क्रियापदम् अस्ति। वयं पश्यामः। अभवत्। किम् अभवत्? सर्वम् अभवत्। सर्वं कीदृशम् अभवत्? नवम् अभवत्। नाम पुरातनमासीत्, इदानीं पुनः नवं वा अत्यन्तं नूतनम् इति वा? नवम् इव अभवत्। कथम् इव अभवत्? सर्वम् अभवत्। सर्वं कथमिव अभवत्? नवम् इव अभवत्।
कदा अभवत् तस्मिन् नवे महीपाले तस्मिन् महीपाले नवे महीपाले तत्र व्याकरणदृष्ट्या सति सप्तमी इति वदामः। रघु महाराजः नूतनतया सिंहासनं प्राप्तवान् नाम महाराजत्वेन दायित्वं स्वीकृतवान्। तदा यदा रघुः महीपालः जातः तदा नाम पूर्वं दिलीपः आसीत् इदानीं रघुः महाराजः जातः। यदा रघुः महीपालः जातः नूतनः महीपालः जातः तदा सर्वं नवम् इव अभवत् इति। इदानीम् एकवारम् अन्वयं पश्यामः अनन्तरं विवरणं पश्यामः। अन्वयः कः इति पश्यामः। पुपुषुः उत्कर्षं पुपुषुः के उत्कर्षं पुपुषुः गुणाः उत्कर्षं पुपुषुः केषां गुणाः पंचानामपि भूतानां पंचभूतानामपि गुणाः उत्कर्षं पुपुषुः। पंचभूतानि सन्ति ते उत्कृष्टरूपेण पुष्टिं प्राप्तवन्तः इति। तस्मिन् अत्र रघुः अस्ति तस्मिन् इति पूर्वं सः रघुः इति दृष्टवन्तः। इदानीं तस्मिन् इति रघौ नवे महीपाले जाते सति यदा रघुः नूतनतया महीपालरूपेण महाराजरूपेण विराजमानः अभवत् तदा सर्वं नाम राज्ये यत् अस्ति सर्वं नवम् इव अभवत्। नाम पूर्वं पंचभूतानां विषये उक्तं किल तेषां गुणाः इदानीं नूतनत्वं नावीन्यं प्राप्तवन्तः। पंचभूतानामपि गुणाः नावीन्यं प्राप्तवन्तः। अत्र सती सप्तमी इति उक्तवान् तदेव अत्र प्रदर्शितमस्ति। तस्मिन् नवे महीपाले विद्यमाने विराजमाने सति इति। यदा सति सप्तमी इति वदामः कर्ता क्रिया द्वयमपि सप्तम्यां भवति। अतः सामान्यं लकारेषु यदा लट्लकारः लोट्लकारः इति लकाररूपं पश्यामः तत्र सप्तमी इति न भवति किल। तर्हि कृदन्तक्रियापदं कृदन्तरूपं क्रियापदं यदा भवति तत्र विभक्तिरूपाणि साध्यानि भवन्ति। अतः तादृशक्रियापदानि भवन्ति। अत्र तस्मिन् नवे महीपाले यद्यपि विद्यमाने विराजमाने इति नास्ति वयं तत्र ऊहां कुर्मः। तस्मिन् नवे महीपाले विराजमाने सति सिंहासने विराजमाने सति दायित्वं यदा स्वीकृतवान् तदा सती सप्तमी यदा इति वदामः तदा यदा तदा इति वदामः तस्मिन् सन्दर्भे इति वक्तुम् अयं सती सप्तमी प्रयोगं कुर्मः। अत्र सती सप्तमी प्रयोगः कृतः अस्ति। अतः यदा
रघुमहाराजः राज्यपरिपालनार्थं नियुक्तः तदारभ्य राज्ये सर्वं नूतनमिव अभवत् इति। किं कथम् इति पश्यामः। तत्पूर्वं पञ्चानामपि भूतानां गुणाः इति सन्ति किल। तस्मिन् विषये इदानीं पश्यामः। अग्रिमं तस्य विवरणम् अस्ति, पश्यतु। तर्कशास्त्रम् इति वदामः। तर्कशास्त्रे पदार्थाः इति प्रथमं वदन्ति। द्रव्य गुण कर्म सामान्य विशेष समवाय अभावाः सप्तपदार्थाः इति। अनन्तरं यदा द्रव्यम् इति पश्यामः तत्र आगच्छन्ति पृथिव्यादयः। इदानीं तेषां गुणाः भवन्ति। तस्मिन् विषये अत्र एकः श्लोकः दत्तः अस्ति। पृथिवी पञ्चगुणा तोयं च अथ अनिलः त्रिगुणः द्विगुणो वायुः यत् एकगुणं भवेत् इति। अर्थः तु सरलः एव। पृथिवी तत्र कति गुणाः सन्ति? पञ्चगुणाः सन्ति। पृथिव्यां पञ्चगुणाः सन्ति। तोयं नाम जलम् इत्यर्थः। जले चतुर्गुणाः सन्ति। अनलः नाम अग्निः। अग्निमध्ये त्रयः गुणाः, त्रिगुणः। अनलः त्रिगुणः। अनन्तरं वायुः अस्ति। तत्र द्विगुणो वायुः। द्विगुणः इति अस्ति, द्विगुणो गुणद्वयं वायु। अनन्तरं वियत् नाम आकाशः इत्यर्थः। तत्र एकगुणम् इति। अतः पृथिवी अप् नाम जलम्, तेजस्, वायु, आकाशः इति पञ्चभूतानि सन्ति। पृथिव्यां पञ्चगुणाः सन्ति। जले गुणचतुष्टयं, तेजस् तत्र गुणत्रयं, वायुः तत्र गुणद्वयम्, आकाशः तत्र एकः एव गुणः इति। पुनः अग्रे श्लोकः अस्ति। पञ्चगुणाः के? गुणचतुष्टयं किम् इत्यादिकं पश्यामः। इदानीं पृथिवी इति अस्ति। पृथिव्यां पञ्चगुणाः सन्ति। रूप रस गंध स्पर्श शब्दाः पञ्चगुणाः पृथिव्यां सन्ति। पञ्चगुणाः पृथिव्यां सन्ति। रूप रस गंध स्पर्श शब्दाः एते गुणाः पञ्चगुणाः सन्ति। पृथिव्यां पञ्चगुणाः। अप्सु नाम जले इत्यर्थः। जले चत्वारः गुणाः सन्ति। किं किं? रूप रस स्पर्श शब्दाः। तत्र गन्धः नास्ति। रूप रस स्पर्श शब्दाः चत्वारः गुणाः सन्ति। पृथिवी अप्। अनन्तरं तेजस् तेजसी त्रयो गुणाः सन्ति।
नाम गुणत्रयम्। रूप स्पर्श शब्दाः त्रयः गुणाः तेजसी सन्ति। पृथिवी अप तेजस, अनन्तरं वायुः मरुति। स्पर्श शब्दौ द्वौ गुणौ, स्पर्शः शब्दः इति द्वौ गुणौ स्तः मरुति वायौ। व्योम्नि आकाशे, व्योम्नि च शब्द एव एको गुणः। आकाशे एकः एव गुणः, शब्दगुणकम् आकाशम् इति शास्त्रे वदति। अतः एकः एव गुणः अस्ति। एवं पंचभूतानां गुणाः शास्त्रेषु प्रदर्शिताः सन्ति। पंचभूतानामपि गुणाः प्रदर्शिताः सन्ति। इदानीं कथं ते आसन्? उत्कर्षं पुपुषुः इति दृष्टवन्तः। नाम यद्यपि पंचभूतानि पूर्वमपि आसन्, रघुमहाराजस्य काले अपि ते सन्ति, अग्रेपि भविष्यन्ति एव। किन्तु कथम् उत्कृष्टाः अभवन्, कथं नवमिव अभवन् ते पंचभूतानां गुणाः इत्युक्ते सामान्यं वयं जानीमः। चिन्तयतु, वयम् एकं नूतनं गृहं, एकं पुरातनगृहमस्ति, तत् वयं धनं दत्त्वा स्वीकुर्मः। तदा गृहप्रवेशपूर्वं किं कुर्मः? कुत्र कुत्र न्यूनता अस्ति तत्सर्वं परिवर्तनं कुर्मः। चिन्तयतु, भूतलमस्ति, तत्र टैल्स् एव नास्ति, अतः वयं नूतनतया टैल्स् स्थापयामः। अनन्तरं पेंटिंग लेपनं, वर्णलेपनं नूतनतया कुर्मः। वुड् वर्क् यद् आवश्यकम् अस्माकम् इच्छानुसारं वुड् वर्क् कुर्मः। अनन्तरं कुत्र कुत्र दीपाः अपेक्षिताः सन्ति तत्सर्वं नूतनतया वयं कुर्मः। जलव्यवस्था कथमस्ति इति पश्यामः। तत्र विद्यमान न्यूनत्वं निष्कास्य नूतनतया स्थापयामः, जलव्यवस्थां कुर्मः। अनन्तरं वायुः सम्यक् आगच्छति वा, तदर्थं व्यवस्था अस्ति वा, तत्र न्यूनता अस्ति, तस्य निवारणं कुर्मः। अनन्तरम् उद्यानमस्ति वा, उद्यानं नास्ति, तत्र लघुवाटिका निर्माणं कुर्मः। आधुनिककाले उपरि वयम् एक लघुवाटिकां कुर्मः आधुनिककाले। एवं पुरातनगृहमेव तत्र वयं किं कुर्मः? नूतनत्वम् आनयामः। पूर्वं यदा पश्यामः तत् पुरातनगृहम्, इदानीं परिवर्तनं सर्वं यदा कुर्मः, कथं शोभते गृहं, नूतनम् इव शोभते। वस्तुतया नूतनगृहं न, पुरातनगृहमेव। पुरातनगृहं वयं नूतनगृहम् इव कृतवन्तः। एवमेव पंचभूतानि एतानि एव। किन्तु रघुमहाराजः यदा दायित्वं स्वीकृतवान् तत्र परिवर्तनम् आनीतवान्। चिन्तयतु, पूर्वं गमनमार्गः अस्ति किल, सम्यक् नास्ति,
अतः गमनागमनार्थम् उत्तममार्गस्य निर्माणं करोति। जलव्यवस्था नास्ति, अतः जलव्यवस्थां करोति, जलाशयानां निर्माणं करोति। अनन्तरं वनप्रदेशस्य निर्माणं करोति। एवं यत्र यत्र आवश्यकता अस्ति, पूर्वं कुत्र न्यूनता आसीत् तस्य निवारणं कृत्वा जनानां सौकर्यार्थं सः नूतनत्वम् आनीतवान् सर्वेषु क्षेत्रेषु। अतः यद्यपि पंचभूतानि सन्ति तेषां गुणाः समानाः एव, किन्तु एषः तस्य नवीकरणं कृतवान्, रघुः नवीकरणं कृतवान् इति कारणेन नवम् इव भाति। तेषां गुणाः नवत्वं प्राप्तवन्तः। अतः सर्वं नाम यत्किमपि स्वीकरोतु, पृथ्वी संबंध विषयः भवतु, जल संबंधः विषयः भवतु, वायु संबंधः विषयः भवतु, अग्नि संबंधः तेजस् संबंधः विषयः भवतु, आकाश संबंधः विषयः भवतु, सर्वत्र सः नावीन्यम् आनीतवान् इति कारणेन तस्मिन् नवे महीपाले सर्वं नवमिव अभवत्। नाम वस्तुतया नूतनं न, पूर्वतनमेव, किन्तु नावीन्यं सः आनीतवान् इति कारणेन नवमिव शोभते इति अत्र श्लोकः उक्तः अस्ति। श्लोकस्य अर्थः एवमस्ति। एकवारं श्लोकं पश्यामः। पञ्चानामपि भूतानाम् उत्कर्षं पुपुषुर्गुणाः नवे तस्मिन् महीपाले सर्वं नवमिवाभवत्। अत्र उत्प्रेक्षा इति अलङ्कारः। सामान्यम् इव इति शब्दः उपमावाचकरूपेण भवति, कुत्रचित् उत्प्रेक्षालङ्काररूपेण उत्प्रेक्षालङ्कारं सूचयति। अतः अत्र कारणं वस्तुतया नवं न, नवम् इव, सर्वं पुरातनमेव, किन्तु तत्र नावीन्यम् आनीतम् इति कारणेन सर्वं नूतनमिव दृश्यते इत्यर्थः। अग्रिमविषयः, अग्रिमश्लोकः। इदानीं रघुमहाराजः यदा दायित्वं स्वीकृतवान् तदारभ्य जनाः सन्तुष्टाः, जनानां सौकर्यनिमित्तं यत् यत् करणीयं तत्सर्वं सः कृतवान्। अतः इदानीं सर्वे प्रशंसां कुर्वन्ति। तस्य स्थानं प्रतिष्ठितं स्थानम् अभवत्। इदानीम् अग्रिमश्लोके कालिदासः वदति, यथा प्रह्लादनाच्चन्द्रः प्रतापात् तपनो यथा तथैव सोऽभूदन्वर्थो राजा प्रकृतिरञ्जनात्। पुनः श्लोकं पश्यामः, अनन्तरं पदच्छेदं कुर्मः। यथा प्रह्लादनाच्चन्द्रः प्रतापात् तपनो यथा तथैव सोऽभूदन्वर्थो राजा प्रकृतिरञ्जनात्। पदविभागं कुर्मः। इदानीं पदच्छेदः। यथा प्रह्लादनात् चन्द्रः
प्रतापात् तपनः यथा तथा एव सः अभूत् अन्वर्थः राजा प्रकृतिरञ्जनात्। पश्यतु, अभूत् इत्येव क्रियापदम् अस्मिन् श्लोके। अभवत्, अभूत् इति। अत्र कः अभूत् इति प्रश्नं पृच्छामः। चन्द्रः अभूत्, तपनः अभूत्, राजा अभूत् इति। कीदृशः अभूत्? अन्वर्थः अभूत्। चन्द्रः अन्वर्थः अभूत्, तपनः अन्वर्थः अभूत्, राजा अन्वर्थः अभूत्। अन्वर्थः नाम, अन्वर्थ इति पदस्य अर्थः कः? अर्थम् अनुगतः, अर्थम् अनुतिष्ठति इत्यर्थः। अतः सरलतया तस्य अन्वयं पश्यामः। यथा चन्द्रः अन्वर्थः अभूत्। कथं, केन कारणेन, कस्मात् कारणात् चन्द्रः इति शब्दः अन्वर्थः अस्ति? प्रह्लादनात्। आह्लादनं करोति। आह्लादनं नाम सन्तोषं जनयति। सन्तोषः, सन्तोषजनकः अस्ति, सन्तोषं जनयति। अतः चन्द्रः इति शब्दः सार्थकः अस्ति। अन्वर्थः नाम अर्थभरितः, उचितः शब्दः इत्यर्थः। अन्वर्थः अभूत्। तपनः, किमर्थं तपनः इति शब्दः आगतः? प्रतापात्। चन्द्रः इति शब्दः आह्लादनात्, प्रह्लादनात् आगतः। प्रह्लादकारणेन चन्द्र इति शब्दः आगतः। तपनः इति शब्दः प्रतापात् आगतः, तदा अन्वर्थः जातः। एवं सः रघुः राजा इति पदं प्राप्तवान्। कारणं किं? प्रकृतिरञ्जनात्। जनानां सन्तोषकारणेन राजा इति शब्दः अन्वर्थः जातः। सः चन्द्रस्य नाम उचितनाम अभूत्। कारणं किम्? आनन्दं ददाति, आनन्दयति इति कारणेन। प्रह्लादनात् इति। सूर्यः, तपनः इति तस्य शब्दः प्राप्तः। उचितः शब्दः अस्ति, सार्थकः शब्दः अस्ति, अर्थम् अनुतिष्ठति। कारणं किं? प्रतापात्। एवं राजा इति शब्दः, उचितः शब्दः प्राप्तः। अन्वर्थः अभूत्। कारणं किं? प्रकृतिरञ्जनात् इति। अत्र प्रह्लादन इति अर्थः, तदेव कारणमस्ति। इदानीं चन्द्रः इति शब्दः कथम् आगच्छति? तादृशशब्दस्य व्युत्पत्तिः कथं? धातूनां मध्ये सदी इति एकः धातुः अस्ति।
चदि आह्लादने इति। चदि इति धातोः अर्थः कः, कस्मिन् अर्थे आगच्छति? आह्लादने इत्यर्थः। आह्लादने इति अर्थे चदि इति धातुः इति। अतः तस्मात् चन्द्रः इति रूपं सिद्ध्यति। चदि इति धातुः, चदि इति धातोः कारणात् तस्मात् चन्द्रः इति शब्दः समागतः। चदि इति धातोः कः अर्थः? आह्लादनम् इत्यर्थः किल। चन्द्रः किं करोति? आह्लादयति जनान् सर्वान्। अतः यः आह्लादयति जनान् सः कः? सः चन्द्रः इति। अतः चन्द्र इति शब्दः उचितः शब्दः अस्ति। तस्य कार्यं तस्य नामधेयं द्वयमपि उचितं। सः आह्लादयति, यः आह्लादयति, आह्लादन अर्थ धातुः अस्ति चदि, तस्मात् आगतः शब्दः अस्ति चन्द्रः। अतः चन्द्र इति शब्दः। अनन्तरं चन्द्रस्य कार्यं द्वयमपि उचितम् अस्ति। अतः आह्लादनात् चन्द्रः इति शब्दः अन्वर्थः अस्ति। आह्लादनात् चन्द्रः अन्वर्थः अस्ति। तस्य नाम उचित नाम अस्ति। एवमेव तपनः नाम सूर्यः। कुतः शब्दः आगच्छति? तपनः इति शब्दः निष्पत्तिः कुतः इति चेत् तप इति धातुतः। तप संतापे इति, संतापे अर्थे तप इति धातुः भवति। अतः संतापयति जनान् सूर्यः। अतः सूर्यस्य तपनः इति नाम अत्यंत उचित नाम अस्ति। तस्य नामधेयम् अत्यन्तम् उचितम्, अर्थभरितं, तदेव अन्वर्थः। तपनः अन्वर्थः। अतः तपनः इति यदा वदामः, तप इति धातुः संतापार्थे भवति। अतः संतापयति सूर्यः। अतः अन्वर्थः, तपनः अन्वर्थः प्रतापात्। एवं राजा इति शब्दः, तस्य निष्पत्तिः कुतः कथम् इति चेत् राजिर् इति धातुः राजिर्दीप्तौ इति तस्य अर्थः। अत्र रञ्जनम् इति कालिदासः अर्थं स्वीकृतवान्। कथं स्वयं स्वेच्छानुसारं स्वीकरोति वा इति चेत्, सः तु कालिदासः वाग्देव्याः अनुग्रहेण सः उक्तवान्। अनन्तरं प्रमाणमपि अस्ति। राजा इति शब्दः रञ्जनार्थं सूचयति बोधकः शब्दः इति प्रमाणमपि अस्ति। महाभारते एवम् अस्ति, रञ्जिताश्च प्रजाः सर्वाः तेन राजेति शब्दते। राजा इति शब्दघोषं शब्दप्रयोगं वयं कुर्मः। कारणं किं? सर्वाः प्रजाः रञ्जिताः तेन, तेन महाराजेन, नृपेण,
अथवा यः शासनं करोति तेन सर्वाः प्रजाः अर्जिताः भवन्ति, तदा तं किम् इति वदामः? राजा इति। राजेति शब्दते, शब्दप्रयोगं कुर्मः, नाम पदप्रयोगः। तस्य अर्थः कः? सः जनान् आनन्दयति। अतः रञ्जिताः प्रजाः। अतः एव प्रजा, पश्यतु कालिदासस्य प्रयोगं श्लोके पश्यतु, तत्र प्रकृतिरञ्जनात् इति। सर्वेषां जनानां, मनुष्याणां, जीवराशीनां प्रकृति इति वदामः, सर्वं वयं स्वीकर्तुं शक्नुमः। अतः सर्वेषाम् आनन्दं सः ददाति इति कारणेन राजा इति शब्दः उचितः शब्दः, सार्थकः शब्दः, अतः अन्वर्थः। अन्वर्थनामधेयम् अस्ति। अतः एकस्य संस्कृतपदस्य यदि वयं पश्यामः, एकस्मात् धातोः सर्वेषां पदानां निष्पत्तिः भवति। मूलं तु धातुः भवति। अतः धातोः मूलात् शब्दानां निष्पत्तिः भवति। अतः अत्र चन्द्र इति शब्दः, एवं तपनः इति शब्दः, एवं राजा इति शब्दः, तेषां शब्दानां मूलधातवः सन्ति। चदि इति धातुः, तप इति धातुः, राजिर् इति धातुः। धातूनाम् अर्थमपि वयं दृष्टवन्तः। धातोः यः अर्थः अस्ति तम् अर्थम् अनुधावति। यदा चन्द्रः भवति, पूर्णचन्द्रं दृष्ट्वा जनाः आनन्दम् अनुभवन्ति, जनानाम् आह्लादनं करोति। अतः तस्य शब्दस्य, चन्द्र इति पदस्य अर्थः उचितः। एवमेव तपनः, सः तापयति, अतः उचितः अर्थः। एवं राजा जनानां सर्वेषाम् आनन्दं जनयति। अतः प्रकृतिरञ्जनात् राजा इति शब्दः उचितः शब्दः, अन्वर्थः शब्दः। एवं एकस्य शब्दस्य निष्पत्तिः, तस्य अर्थः, कथं सः शब्दः अर्थभरितः अस्ति, सार्थकः शब्दः अस्ति इति अत्र प्रदर्शितवान्। कालिदासस्य उद्देशः कः इति चेत्, राजा इति शब्दस्य मुख्यत्वम् अस्ति। पूर्वस्मिन् श्लोके महीपाले इति उक्तवान्। तत्र महीपालः नाम देशस्य रक्षणं करोति। मही नाम भूमिः, भूदेशस्य, भूप्रदेशस्य रक्षणं करोति इत्येव अर्थः। किन्तु तस्य शासनद्वारा सर्वत्र आनन्दः एव अस्ति। अतः जनाः आनन्दम् अनुभवन्ति। केवलं जनाः इति न, जन्तवः, पशुपक्षिणः, तृणानि, कीटाः,
सर्वे आनन्दम् अनुभवन्ति। अतः राजा इति शब्दस्य विशेषः अर्थः अस्ति। सः अर्थः अत्यन्त उचितः अर्थः अस्ति, सार्थकः शब्दः अस्ति। अर्थः कः? प्रकृतिरञ्जनम् इति। प्रकृतिरञ्जनात् राजा इति शब्दः अन्वर्थः अस्ति। एवं पूर्वं राज्ये नावीन्यम् आनीतवान् इति उक्तवान्। तेन कारणेन सर्वे जनाः सन्तुष्टाः। अतः राजा इति शब्दः अत्यन्त उचितः शब्दः। अत्र उपमालङ्कारः अस्ति, ज्ञातुं शक्नुमः। यथा तथा इति प्रयोगः अस्ति। यथा तथा इति अस्ति सामान्यं, तत्र उपमालङ्कारः भवति। यथा अनन्तरम् उपमानं भवति, तथा अनन्तरम् उपमेयं भवति। यथा चन्द्रः तथा राजा, यथा तपनः तथा राजा। अत्र उदाहरणद्वयं दत्तवान् अस्ति। अतः एतस्य नाम मालोपमा इति वदामः। एकमेव पुष्पमस्ति चेत् पुष्पमित्येव वदामः। पुष्पाणां गणः अस्ति चेत् माला इति वदामः। अतः एकमेव उपमानमस्ति, केवलं पूर्णोपमा इत्येव, अथवा ऋक्तोपमा चेत् ऋक्तोपमा, केवलम् उपमा इति भवति। एकस्मिन् एव श्लोके अनेकम् उपमानं भवति, तत्र मालोपमा इति भवति। अतः अत्र चन्द्रः इति एकम् उपमानं, तपनः इति एकम् उपमानमस्ति। अत्र उपमेयं राजा इति अस्ति। यथा तथा इति उपमावाचकम् अस्ति। तर्हि सादृश्यं किम्? अन्वर्थः अभूत्, अन्वर्थः जातः। तत्र एकैकस्य कारणं वदति। चन्द्रः अन्वर्थः अस्ति, कारणं किं? प्रह्लादनात्। प्रह्लादनात् चन्द्रः अन्वर्थः, सार्थकः शब्दः। चन्द्र इति शब्दः सार्थकः शब्दः। तपनः अन्वर्थः अभूत्। तपनः इति शब्दः सार्थकः जातः, कारणं किं? प्रतापात्। एवं राजा इति शब्दः अन्वर्थः अस्ति। तस्य कारणं किं? प्रकृतिरञ्जनात्। अतः अन्वर्थः अभूत् इति सादृश्यम् अस्ति। सामान्यधर्मः, साधारणधर्मः इति वदामः। यथा चन्द्रः प्रह्लादनात् अन्वर्थः अभूत्, यथा तपनः प्रतापात् अन्वर्थः अभूत्, तथा एव सः रघुः राजा इति अन्वर्थः। कारणं किं? प्रकृतिरञ्जनात् अन्वर्थः अभूत्। राजा, राजा इति शब्दः पदं, स्थानं प्रकृतिरञ्जनात् अन्वर्थः अभूत्। अतः अन्वर्थः एव अन्वर्थः अभूत् इति सादृश्यम्। उपमेयं राजा, उपमानं चन्द्रः, तपनः, अनन्तरं सादृश्यं
यदा पश्यामः अन्वर्थः अभूत् उपमावाचकं यथा तथा एवम् अस्मिन् श्लोके उपमालङ्कारस्य प्रयोगः कालिदासेन कृतः। एकवारं श्लोकं पठित्वा अग्रिमश्लोकं प्रति गच्छामः। यथा प्रह्लादनाच्चन्द्रः प्रतापात् तपनो यथा तथैव सोऽभूत् अन्वर्थो राजा प्रकृतिरञ्जनात्। अग्रिम श्लोकं प्रति गच्छामः। कामं कर्णान्तविश्रान्ते विशाले तस्य लोचने चक्षुष्मत्तातु शास्त्रेण सूक्ष्मकार्यार्थदर्शिना। पदच्छेदं पश्यामः। कामं कर्णान्तविश्रान्ते विशाले तस्य लोचने चक्षुष्मत्ता तु शास्त्रेण सूक्ष्म कार्यार्थदर्शिना। इदानीं अर्थः कः? अत्र क्रियापदम् अस्ति वा इति चेत् साक्षात् क्रियापदस्य प्रयोगः न कृतः। अतः वयम् ऊहां कुर्मः। सामान्यं क्रियापदं नास्ति चेत् अस् धातु अस्ति किल, अस्ति भवति, तस्य प्रयोगं वयं कुर्मः। तस्य रघोः लोचनं लोचने इति द्विवचनमस्ति। अस्ति स्तः, आसीत् आस्ताम्, अतः आस्ताम्, के आस्ताम्, लोचने आस्ताम्, कीदृशे लोचने आस्ताम्, विशाले लोचने आस्ताम्, तस्य विशाले लोचने आस्ताम्। कियत् कथं केवलं विशालत्वं, दीर्घत्वमपि अस्ति। अतः तदर्थं कर्णान्तविश्रान्ते, कर्णपर्यन्तं आयतलोचना इत्यादिकमपि वयं वदामः किल। आयतलोचनः आसीत्, कर्णपर्यन्तं तत्र दृष्टिः अस्ति, तस्य कर्णपर्यन्तं नाम किञ्चित् दीर्घनयनम् इत्यर्थः। मनुष्याणां सौन्दर्यवर्णनं यदा करोति तस्मिन् सन्दर्भे एतादृशं वदन्ति, तस्य आकृतिविशेषं यदा वर्णयन्ति तदा एकैकस्य अवयवस्य लक्षणं वदन्ति। अत्र विशालः, विशालनयनः, विशाललोचनः आसीत् रघुः। अतः कामं तत् सत्यं, वास्तविकं तदेव। तस्य विशाले लोचने कामं सत्यं। किं सत्यमस्ति? कर्णान्तविश्रान्ते आस्तामिति सत्यं, वास्तविकम् अस्ति एव। नाम बाह्यनेत्रं वदति,
बाह्य नेत्रं वदति, किन्तु वस्तुतया नेत्रस्य कार्यं किं? दर्शनं, दृष्टिः। किन्तु रघुमहाराजः कथं पश्यति? केवलं वस्तूनां दर्शनं बाह्य नेत्रतः पश्यामः, किन्तु सः तो राज्यपरिपालनं करोति, तस्य दृष्टिः सर्वत्र भवेत्। कुत्र न्यूनता अस्ति, कुत्र जनाः कष्टम् अनुभवन्ति, तस्य कारणं किं, तस्य परिहारः कः, सर्वं चिन्तनीयम्। कः धर्मं करोति, कः अधर्मं करोति, एतत् सर्वं तेन परिशीलनं करणीयम्। तर्हि केवलं बाह्य नयनेन प्रयोजनं नास्ति, आन्तरिकं नयनम् आवश्यकम्। तदेव वदति शास्त्रेण एव तस्य दर्शनम् आसीत्। कारणं नीतिशास्त्रं राज्यपरिपालनम् इति अस्ति, राजनीतिः इति वदामः। राजनीतिशास्त्रे सर्वं विवरणम् उक्तमस्ति, शास्त्रमेव प्रधानम् अस्ति, नीतिशास्त्रं, धर्मशास्त्रम्। अतः धर्मशास्त्रदृष्ट्या यदा पश्यति, परिपालनं करोति, सः विवेकी भवति, सः सर्वं सम्यक् करोति। अतः एव वाक्यमस्ति शास्त्रं चक्षुः विवेकिनाम् इति। शास्त्रमेव नेत्रमस्ति, शास्त्रमेव नेत्रमस्ति। केषां? विवेकिनाम्। विवेकयुक्तानां मनुष्याणां शास्त्रमेव नेत्रम्। अतः रघुः तु विवेकी अस्ति, अतः सर्वं शास्त्रद्वारा पश्यति। अतः धर्मशास्त्रद्वारा, न्यायशास्त्रद्वारा, राजनीतिशास्त्रद्वारा सः सर्वं पश्यति इति कारणेन सूक्ष्मान् अंशान् सः सम्यक् अवगच्छति। इदानीं शास्त्रं चक्षुः इति उक्तवन्तः किल? शास्त्रेण एव सर्वं सूक्ष्मान् अंशान् दृष्टवान् इति कालिदासः उक्तवान् अस्ति। तस्य विवरणदृष्ट्या एकः श्लोकः अत्र दृश्यते। अनेक संशयोच्छेदि परोक्षार्थस्य दर्शकम् सर्वस्य लोचनं शास्त्रं यस्य नास्ति अंध एव सः। यस्य नास्त्यंध एव सः। सर्वस्य लोचनं शास्त्रं। सर्वं ज्ञातुं शक्नुमः। अतः सर्वं ज्ञातुम् एकं दिव्यं नेत्रम् अस्ति, तदेव शास्त्रम् इति। शास्त्रं सर्वस्य लोचनम् अस्ति। यस्य शास्त्रमिति लोचनं नास्ति, शास्त्रज्ञानं नास्ति, यद्यपि बाह्यनेत्रमस्ति तथापि सः अन्धः एव। सः अन्धः एव। समस्यानां निवारणं कर्तुम् असमर्थः भवति सः, यः शास्त्रज्ञानविहीनः अस्ति। यः शास्त्रज्ञानं जानाति, शास्त्रज्ञः अस्ति, सर्वं साधयितुं शक्नोति। कारणं शास्त्रमेव नेत्रमस्ति, तद्वारा दृष्ट्वा सर्वं सः साधयति। शास्त्रं किं किं करोति? नेत्रं प्रदर्शयति किल, किम् अस्ति इति दर्शयति किल। एवं शास्त्रमिति लोचनं किं दर्शयति? अनेक संशय
संशयोच्छेदी जनानां मनसि संशयाः उत्पन्नाः भवन्ति। किं करोमि, एवम् एका समस्या आगता, परिहारः कः, कथं वा क्लेशात् बहिरागच्छामि, क्लेशनिवारणं कथं स्यात्, सर्वं विचारयति। अन्तरङ्गे चिन्तनमागच्छति, कथं तस्य परिष्कारः भवति। यदि शास्त्रं पश्यामः, शास्त्रेषु सर्वविध चर्चाः भवन्ति, विचाराः भवन्ति। अतः शास्त्रस्य द्वारा, शास्त्रद्वारा निवारणं भवति। समानश्लोकं प्रदर्शयतु भगिनी। प्रत्यक्षं यदस्ति तदेव न परोक्षार्थस्य दर्शकं। सामान्यं बाह्यं नेत्रमस्ति किल, तद् प्रत्यक्षरूपेण यद् अस्ति, अस्माकं पुरतः यदस्ति तदेव दर्शयितुं शक्नोति। किन्तु शास्त्रम् इति यद् लोचनमस्ति तत् परोक्षवस्तु यदस्ति तदपि दर्शयितुं शक्नोति। अतः एव सर्वविध निवारणं, समस्यानां निवारणं करोति। अनन्तरं प्रत्यक्ष रूपेण यदस्ति तदेव वस्तु प्रदर्शयति इति न, परोक्ष अर्थस्यापि दर्शनं करोति, दर्शयति। अनेक संशयोच्छेदि परोक्षार्थस्य दर्शकं लोचनं। तस्य नाम किं? शास्त्रम् इति। शास्त्रं नाम लोचनम् अस्ति। तत् सर्वस्य, सर्वविधस्य, सर्वविधजनानाम् अपि लोचनम् अस्ति। अतः सर्वस्य लोचनं शास्त्रम्। यदि तत् लोचनं नास्ति तर्हि तस्य एक नाम भवति अन्धः इति। सः अन्धः भवति। नाम बाह्यनेत्रमस्ति, पुरतः यानि वस्तूनि सन्ति तत्सर्वं द्रष्टुं शक्नोति, किन्तु तद् वास्तविकं न। आन्तरिकं लोचनम् एकमस्ति, शास्त्रज्ञानमिति। तद्वारा एव सम्पूर्णं लोकं द्रष्टुं शक्नुमः। सर्वविध निवारणं, समस्या निवारणं कर्तुं वयं शक्नुमः। अतः सर्वस्य लोचनं शास्त्रम्। अतः एव पूर्वम् उक्तमस्ति किल, शास्त्रं चक्षुः विवेकिनाम्। अतः जनाः शास्त्रज्ञानसम्पादनार्थं बाल्यकालात् अभ्यासं कुर्वन्ति, प्रयत्नं कुर्वन्ति। रघूनां विषये यदा वदति शैशवे अभ्यस्तविद्यानाम् इति वदति। अतः तादृशं रघूनां जीवनम् आसीत्। अत्र रघुः अपि शास्त्रदृष्ट्या सर्वं पश्यति। अतः यद्यपि बाह्यनेत्रद्वयम् अस्ति, अस्तु, किन्तु रघुः सूक्ष्मकार्यार्थदर्शिना शास्त्रेण एव आसीत्। सः सूक्ष्मान् विषयान् ज्ञात्वा कथं करणीयं, कदा करणीयं, किमर्थं करणीयं तत्सर्वं ज्ञात्वा कार्यं साधयति। कार्यसाधनदृष्टिः शास्त्रद्वारा एव। तदा एव चक्षुष्मत्ता इति भवति। सः नेत्रयुक्तः इति भवति। केवलं बाह्यनेत्रमस्ति इति चेत् नेत्रयुक्तः इति न, किन्तु शास्त्रज्ञानमस्ति तदा एव सः नेत्रयुक्तः, चक्षुष्मत्ता इति भवति।
कथं केन कारणेन चक्षुष्मत्ता इति भवति? शास्त्रेण एव। यदि शास्त्रज्ञानमस्ति तदा एव भवति। अतः रघुः शास्त्रेण एव आसीत्, नाम केवलं बाह्यनेत्रं तदुपयुज्य कार्यं करोति इति न। इदानीं वयं जानीमः किल, यद्यपि नेत्रस्य दर्शनशक्तिः नास्ति तथापि कार्याणि कुर्वन्ति, कार्यालयं गच्छन्ति, विद्यालयं गच्छन्ति, सम्यक् पठन्ति, कार्यालयं गच्छन्ति, उन्नतस्थाने भूत्वा कार्यं कुर्वन्ति एव। अतः बाह्यनेत्रं विनापि कार्यं कर्तुं शक्नुमः। किन्तु यदि शास्त्रज्ञानं भवति, विद्याज्ञानं भवति, तदा सर्वं वयं कर्तुं शक्नुमः। अतः चक्षुष्मत्ता सूक्ष्मकार्यार्थदर्शिना शास्त्रेण एव आसीत् रघुः इति अत्र तस्य विवरणं किञ्चित् पश्यामः कथम् उक्तमस्ति इति। दिलीपविषये यदा वदति सर्वं साधितवान् दिलीपः शास्त्रेण इति। शास्त्रेषु अव्याहता बुद्धिः इति दिलीपस्य विषये यदा कालिदासः वर्णयति, सर्वविधकार्यं सः कथं साधयति? शास्त्रज्ञानेन। शास्त्रेषु अव्याहता बुद्धिः, अविच्छिन्नज्ञानं, नाम सर्वविषयेषु सः विषयेषु ज्ञानं प्राप्तवान् शास्त्रद्वारा। अतः शास्त्रेषु अव्याहता बुद्धिः इति रघुवंशे प्रथमसर्गे उक्तम्। समानविचारः तिरुकुरळ् मध्ये अस्ति। कण्णुडयर् एन्बवर् कற்றोर् मुगत्तिरण्डु पुण्णुडयर् कल्लादवर् इति। वास्तविकं यद्यपि नेत्रमस्ति, यदि विद्याविहीनः भवति, नेत्रम् इति न तत्र किमपि दोषः अस्ति इत्येव भवति। किन्तु यस्य विद्याबलम् अस्ति, शास्त्रज्ञानम् अस्ति, सः एव चक्षुष्मत्ता इति कालिदासेन उक्तं किल। चक्षुष्मत्ता कथं भवति? शास्त्रेण एव भवति। मुखे यदस्ति तत् सर्वं किं? तदपि दोषः अस्ति इति। पुण्णुडयर् कल्लादवर्। अतः विद्यावान् यः अस्ति, शास्त्रज्ञः अस्ति, सः एव नेत्रयुक्तः इति भवति। नो चेत् यः विद्याविहीनः भवति सः अन्धः एव भवति, सः अन्धः एव भवति इति। इतोपि दण्डिनः उक्तिः अपि अस्ति, तत्सर्वं पुनः अग्रिमवर्गे पश्यामः। अद्य श्लोकत्रयं दृष्टवन्तः, पुनः श्लोकम् उक्त्वा अद्यतनवर्गस्य समापनं कुर्मः। एतस्मिन् श्लोके विद्यमान अवशिष्टान् अंशान् अग्रिमवर्गे पश्यामः। श्लोकम् उक्त्वा समापनं कुर्मः। कामं कर्णान्तविश्रान्ते विशाले तस्य लोचने चक्षुष्मत्ता तु शास्त्रेण सूक्ष्मकार्यार्थदर्शिना। वदतु संस्कृतं, जयतु भारतम्। नमस्कारः।